संपूजयामि। ओम सुमुखाय नमः। ओम एकदन्ताय
So please pray Lord Mahaganapati and repeat the mantra with us. Om Gajarana Bhuta Ganadi Sevitam Apitta Jambu Pala Saravakshitam Umasutam Shoka Vinasha Karanam Namami Yeshwara Padapankajam Agajarana Padmarka Gajarana Aharnisham Anekatantam Tantara Ekatantam Upasmahe Shutascha Ekatantascha Kapila Gajakarnikaha Lambodarascha Vigataha Vignarajaha Vinayakaha Dhrumaketu Ganaध्यक्षः Balatantraha Gajaranaha Kalasankhyaani Namani Yah patet Shrunuyarapi Pujarambe Vivahe cha Praveshe Nirgame tata Sangrame Sarvakaryeshu Vidyastasya Jayate Mushikavahana Modakahasta Shyamalakarna Nilambita Sutra Vamana Rupa Maheshwara Putra Yagna Vinayaka Namaste Mahaganapataye Namaha Anantakoti Prarthana Pradakshana Namaskaraale Samarpayami. Now we completed the Mahaganapati Puja. Now we are going to do the Vishesha Mahasankalpa for Swayamvara Parvati Devi Homa. Please repeat the Sankalpa with us. Thank you. Om Shuklam Bharadram Vishnu Sevarnam Chaturbhujam Prasannavadram Dhyayet Sarvavighnopasantaye. Namo Bhakta Samasta Durita Ayadvara Shri Parameshwara Adhyeya Parameshwara Prityartha Shubhabhya Subheshobhane Murte Adhyakramaha Adhyaparadhe Shweta Varahakalpe Vaivasvata Manvantare Vidunshati-tame Kaliyuge Pratame Pade Jambudvipe Bharatavarshe Bharatakande Neroho Dakshine Parshve Prabhabde Asminne Vartamane Vyavaharike Vyavavadi Shashti Samvatsarana Madhye Swastisri Durmuki Nama Samvatsare Dakshinayane Sharatruto Tulamase Shuklapakshe Adhya Saptamya Pari Ashtamya Shubhadito Vasaraha Induvasara Vittaya Shubhayoga Shubhakarana Evam Guna Shravana Nakshatra Vittaya Shubhayoga Shubhakarana Evam Guna Sadala Visheshena Vishishtaya Tasya Vartamanaya Anyadesha Vasina Syaha Yajamanasya
संकल्प उत्तर फल्गुनी नक्षत्रे कन्या रासौ जातस्य अनुचिन अंतिम नामधेयस्य अश्विनी नक्षत्रे मेष रासौ जातायाः अनुचिन गालिस्वर नाम्याः मृगशीर्षो नक्षत्रे वृषभ रासौ जातायाः ललटिना इलिना नाम्याः पुष्य नक्षत्रे कर्कटक रासौ जातायाः विखालौ एंड्री नाम्याः आश्लेषा नक्षत्रे कर्कटक रासौ जातस्य स्त्रीनालिना नाम्याः ज्येष्ठा नक्षत्रे वृश्चिक रासौ जातायाः एंटोनोवा इलिया नाम्याः अश्विनी नक्षत्रे मेष रासौ जातेभ्यः तन्नो एंड्री नाम्याः श्रवण नक्षत्रे मकर रासौ जातस्य दुर्गाचोवा स्वेटलाना नाम्याः अपभरणी नक्षत्रे मेष रासौ जातायाः विधिना वर्वरा नाम्याः आश्लेषा नक्षत्रे कर्कटक रासौ जातस्य दाक्षिणा कुमारा नाम्याः ज्येष्ठा नक्षत्रे वृश्चिक रासौ जातस्य विधिना नटालिया नाम्याः कृत्तिका नक्षत्रे मेष रासौ जातस्य अल्डुनेन्कोवा स्वेटलाना नाम्याः अपभरणी नक्षत्रे मेष रासौ जातस्य विसिलोवा नडेस्टा नाम्याः पूर्व फल्गुनी नक्षत्रे सिंह रासौ जातस्य बुलुटा उल्गा नाम्याः पुनर्वसु नक्षत्रे मिथुन रासौ जातस्य वल्टिना इलिना नाम्याः आर्द्रा नक्षत्रे मिथुन रासौ जातस्य रुल्केविच टट्याना नाम्याः पूर्व प्रोष्ठपदा नक्षत्रे मीन रासौ रेवती नक्षत्रे मीन रासौ जातस्य गीकना नाम्याः पुष्य नक्षत्रे कर्कटक रासौ जातस्य दीपिका उल्गा नाम्याः हस्त नक्षत्रे कन्या रासौ जातस्य वंशिकोवा मरिया नाम्याः हस्त नक्षत्रे कन्या रासौ जातस्य निगाडवा ऐरिना नाम्याः महानक्षत्रे सिंह रासौ जातस्य पोस्देया बलिया नाम्याः महानक्षत्रे सिंह रासौ जातस्य ग्रोन्स्काया अनस्तस्या नाम्याः अनुराधा नक्षत्रे वृश्चिक रासौ जातस्य स्कुटिना अलेक्सेंड्रा नाम्याः उत्तर प्रोष्ठपदा नक्षत्रे मीन रासौ जातायाः सुबोलेवा एलिजाबेटा नाम्याः पुष्य नक्षत्रे कर्कटक रासौ जातायाः सिटिएवा फातिमा नाम्याः मूला नक्षत्रे धनुर्रासौ जातस्य कोर्निरोवा लुड्मिला नाम्याः
श्रवण नक्षत्रे मकर राशौ जातस्य सग्रदस्कया नाम्याः शतविषक नक्षत्रे कुंभ राशौ जातस्य सुलोरित अनिता नाम्याः अश्विनी नक्षत्रे मेष राशौ जातस्य पावचूला लुड्मिला नाम्याः रेवती नक्षत्रे मीन राशौ जातस्य एंटोवा ओल्गा नाम्याः धनिष्ठा नक्षत्रे कुंभ राशौ जातस्य तयोगिना किसिनिया नाम्याः मृगशीर्षो नक्षत्रे मिथुन राशौ जातस्य सर्पोवा लूरा नाम्याः विशाखा नक्षत्रे तुला राशौ जातस्य पुष्पिनिधिया नाम्याः धनिष्ठा नक्षत्रे कुंभ राशौ जातस्य पुष्पिना स्वेट्लाना नाम्याः चित्रा नक्षत्रे तुला राशौ जातस्य युलिया नाम्याः उत्तराषाढ़ा नक्षत्रे मकर राशौ जातस्य नाल्पवा ओल्गा नाम्याः ज्येष्ठा नक्षत्रे वृश्चिक राशौ जातस्य उत्तर फल्गुनी नक्षत्रे कन्या राशौ जातस्य अरिष्टो वा ईना नाम्याः मूला नक्षत्रे धनुर राशौ जातस्य दशन ब्रह्मा नाम्याः मूला नक्षत्रे धनुर राशौ पूर्व प्रोष्ठभुजा नक्षत्रे मीन राशौ जातायाः ऐनिवाटोवा ईना नाम्याः आर्द्रा नक्षत्रे वृश्चिक राशौ जातस्य इनिवाटोवा नटालिया नाम्याः धनिष्ठा नक्षत्रे मकर राशौ जातस्य स्वस्तिया पुलिना नाम्याः विशाखा नक्षत्रे तुला राशौ जातस्य स्वस्तिना तोमरा नाम्याः अपहरणी नक्षत्रे मेष राशौ जातस्य पूर्व प्रोष्ठभुजा नक्षत्रे मीन राशौ जातस्य स्वस्मिन् फ्लिप् नामधेयस्य उत्तर प्रोष्ठभुजा नक्षत्रे मीन राशौ जातस्य पटोवा नटालिया नाम्याः पुष्य नक्षत्रे कर्कट राशौ जातस्य गुस्नेत्सोवा अनस्तस्या नाम्याः श्रवण नक्षत्रे मकर राशौ जातस्य लसरेवा याना नाम्याः उत्तर फल्गुनी नक्षत्रे कन्या राशौ जातस्य सुतोवा वैलेंटीना नाम्याः पूर्वाषाढ़ा नक्षत्रम धनुराशि पूर्वाषाढ़ा नक्षत्रे धनुराशौ जातस्य सिबुल्स्कया ईना नाम्याः ज्येष्ठा नक्षत्रम वृश्चिक राशि ज्येष्ठा नक्षत्रे वृश्चिक राशौ जातस्य क्लीमानोवा अनस्तस्या नाम्याः अस्याः यजमानस्य सहकुटुम्बस्य क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याण अभिवृद्ध्यर्थम् अस्याः यजमान्याः यजमानस्य जन्म नक्षत्रे जन्म
उरु श्रुत उरु दोष निवृत्त्यर्थ अस्याः यजमान्याः यजमानस्य अष्टलक्ष्मीः अष्टलक्ष्मी निवास प्राप्त्यर्थं श्रीः प्रसाद फलसिद्ध्यर्थं अस्याः पंचलोकपालक पर्यन्तं प्रधान देवता स्वयंवरा पार्वती देवी प्रभृत महायाग षोडशोपचार यान आवाहनादि हवनाट्यम् अद्य करिष्ये अक्षतामुद्रतो निधाय अभोग्रस्पृश्य Now we are going to invite Lord Varunamurti, who is the protected god for water. After inviting Lord Varunamurti, we will invite the Mahaganapati in the Kalasha. After inviting the Mahaganapati, we will invite the Panchaloka Palakas. The Panchaloka Palakas are Mahaganapati, Durga Devi, Kshetra Palaka, Abhayakara and Vastu Purusha. These five gods are Ashtadip Panchaloka Palakas. And after inviting the Panchaloka Palakas, we will invite the Gauri Triyambaka Rudra. After that, we will invite the Trimurti. The Trimurtis are Vani Hiranyagarbha, that means Brahma, Saraswati. The example of God is generator, operator and protector. Generator, operator and destroyer. These three gods are Brahma, Vishnu and Shivan. And the Devis are Saraswati, Mahalakshmi and Parvati. After inviting the Trimurti, we will invite the Ashtavimshati Nakshatra Devata. There are 27 nakshatras, each nakshatra having each devata. After that, we will invite the Ashtadip Balakas from east to all 8 directions. We are having the each devata. We will invite them, and
and after that Navagraha, 9 planets, and after that we will invite the Yoga Purusha, and for today's Pradhana Devatas, Parivar Devata is Lakshmi Narasimham. The Lakshmi Narasimham God will have in the human body and lion's face. This is the avatar of Mahavishnu. We will invite them. After that, we will invite the Swayamvara Parvati Devi. So please pay attention and please be praying all the Parivara Devatas. Thank you. Om Imame Varasudhiho Madhyasa Pradaya. Amakranyatpaya Krimanamdamanadata Atetuan Avibhaya Mahadevadrasamaya Kumare Kumevar Savanidhanin Srivanudhyayame Paramahayayame Varasridamadanam Om Gananam Svagantim Vame Vikvenamattatvam Jayata Krimanamdamanadata Navisidharadam Asmin Kunde Mahadevadrayame Mahayayame Om Kshetra Sajnaya Mutene Udaya Jata Somrati Dadaya Yeah.